Karma, कर्म कर्म इंद्रििया इंद्रिियाम संयम्यनस स्मरन स्मरण, इंद्रिय अर्थान, विमूढ़ विमूढ़ आत्मा आत्मा మిథ్య మిథ్య ఆచార ఆచార ఉచ్య ఉచ్యియాణి సంయమ్య కర్మేంద్రియాణి సంయమ్య య ఆస్ మనసస్మరన్ ఆస్ మనసస్మరన్ इन्द्रियार्थान् विमूढात्मा इन्द्रियार्थान् विमूढात्मा मिथ्याचारस उच्यते मिथ्याचारस उच्यते कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस उच्यते इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते कर्मेन्द्रियाणि संयम्य य आस्ते मनसास्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारस उच्यते कर्मेन्द्रियाणि संयम्य य आस्ते मनसास्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः सौज्यते those who restrain the external organs of action while continuing to dwell on sense objects in the mind certainly delude themselves and are to be called hypocrites बाह्य कर्मेन्द्रियಗಳನ್ನು ನಿರ್ಗ್ರಹಿಸಿ ಮನಸ್ಸಿನಲ್ಲಿ ಇಂದ್ರಿಯ ವಿಷಯಗಳ ಮೇಲೆ ಚಿಂತಿಸುತ್ತಿರುವವರು ಖಂಡಿತವಾಗಿಯೂ ತಮ್ಮನ್ನು ತಾವು ಮೋಸಗೊಳಿಸಿಕೊಳ್ಳುತ್ತಾರೆ ಮತ್ತು ಅವರನ್ನು ಕಪಟಿ ಎಂದು ಕರೆಯಲಾಗುತ್ತದೆ इंद्रििया इंद्रििया मनसा मनसा नियम्य नियम्य आरभते आरभते अर्जुन अर्जुन कर्म कर्म इंद्रिय इंद्रिय कर्म कर्म योगम योग असक्त सः सः विशिष्यते विशिष्यते यस्त्विन्द्रियाणि मनसा यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन नियम्यारभतेर्जुन कर्मेन्द्रियैः कर्मयोगम् कर्मेन्द्रियैकर्मयोगम् असक्त स विशिष्यते असक्तः स विशिष्यते यस्त्न्द्रियाणि मनसा नियम्यारभतेऽर्जुन यस्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते कर्मेन्द्रियै कर्मयोगम् असक्तः स विशिष्यते यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियै कर्मयोगम्

ಇನ್ ವರ್ಕಿಂಗ್ ವಿತೌಟ್ ಅಟ್ಯಾಚ್ಮೆಂಟ್ ಆರ್ ಸರ್ಟೆನ್ಲಿ ಸುಪೀರಿಯರ್ ಆದರೆ ಓ ಅರ್ಜುನ ಮನಸ್ಸಿನಿಂದ ತಮ್ಮ ಜ್ಞಾನೇಂದ್ರಿಯನ್ನು ನಿಯಂತ್ರಿಸುವ ಮತ್ತು ಕಾರ್ಯೇಂದ್ರಿಯಗಳನ್ನು ಮೋಹವಿಲ್ಲದೆ ಕೆಲಸದಲ್ಲಿ ತೊಡಗಿಸುವ ಕರ್ಮಯೋಗಿಗಳು ಖಂಡಿತವಾಗಿಯೂ ಶ್ರೇಷ್ಠರು नियतम नियतम कुरु कुरु कर्म कर्म त्वम त्वम कर्म।, कर्म कर्म ज्यायो ज्यायो हि हि अर्थ अकर्मणः अकर्मणः शरीर शरीर यात्रा यात्रा अपि अपि च, च च ते न, न न प्रसिद्धयेत प्रसिद्धयेत अकर्मणः अकर्मणः नियतम कुरु कर्मत्वं नियतम कुरु कर्मत्वं कर्मज्यायो ह्य कर्मणः कर्मज्यायो ह्य कर्मणः शरीरयात्रापि चे शरीरयात्रापि च ते न प्रसिद्ध्येदकर्मणः न प्रसिद्ध्येदकर्मणः नियतं कुरु कर्मत्वं कर्म ज्यायोह्यकर्मणः नियतं कुरु कर्मत्वम् कर्म ज्यायोह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येदकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येदकर्मणः नियतं कुरु कर्मत्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न नियतं कुरु कर्मत्वं कर्म ज्यायो ह्य You thus your న్స్ be నాట్ బి పా శ్రేష్ఠవద్దరి ನೀನು ನಿನ್ನ ವಿಹಿತ ವೈದಿಕ ಕರ್ತವ್ಯಗಳನ್ನು ಹೀಗೆಯೇ ನಿರ್ವಹಿಸಬೇಕು ಚಟುವಟಿಕೆಯನ್ನು ನಿಲ್ಲಿಸುವುದರಿಂದ ನಿನ್ನ ದೈಹಿಕ ನಿರ್ವಹಣೆಯೂ ಸಾಧ್ಯವಾಗುವುದಿಲ್ಲ